सर्वेभ्यः श्रीकृष्णवासेभ्यो नमः। पूर्वोक्त एवं विशेषणविशिष्टायाम् अस्यां सुभृतो भगवदाज्ञया भगवत्कैङ्कर्यरूपं लोककल्याणार्थं विश्वशान्त्यर्थं सङ्कल्पितः श्रीमतः गोत्रोद्भवस्य हेजलगोत्रोद्भवस्य ईगलवंशोद्भवस्य सुरेशनामधेयस्य सत्यवती नामध्यायां नमस्विनी नामध्यायां ज्ञानेश्वरी नामध्यायां सह कुटुम्बानां मह्यं सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य अष्टैश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फल पुरुषार्थ इष्ट काम्यार्थ फल सिद्ध्यर्थं मम नूतन वाहन सुदर्शन आवाहन सहित पूजा कैंकर्यम् अहं करिष्ये तदंगा निर्विघ्नता परिसमाप्त्यर्थं श्री विश्वक्सेन ध्यानं कुर्यात् श्रीमान् सूतवदीनाथ गजाशुमुखसेवितः प्रसन्नवनशान्तप्रभाकरसमप्रभः वेत्रपाणिर्षिकेशो विश्वरक्षापरायणः भक्तान्तराय विद्वंसी आर्यामात्यकृपानिधि विश्वक्सेनं सकलविभुतप्रौढसैन्यादिनादं मुद्राचक्रे करतलयुगे शङ्खदण्डौ दधानं मेघश्यामं सुमणिमकुटं पीतवस्त्रशुभाङ्गं ध्यायेद्देवं विजिततनुजं सूत्रवत्या समेतं विश्वक्सेन ఇక్కడ ఒకసారి పైనుంచి లాస్ట్ కాలు మీద వేసినట్టుగా విశ్వక్సేన ధ్యానం కర్యాత్ ఓం తేన దేవాః పవిత్రేణ ఆత్మానం పునరేషితాః తేన సహస్రధారేణ పావమాన్యః పరంతమాం రాజాపత్యం పవిత్రం సర్వోధ్యామహం హిరణ్యం తేన బ్రహ్మవిదోమయం పూజం బ్రహ్మ పునీమహే ఇంద్రస్య సహమా పునాతు सोमस्वस्यावरणसमीक्षा यमो राजा प्रभुनाभिपुनाजमा जातवेदामोदयञ्जातु ओम एन देवा पवित्रेण आत्मानं पुनदेशदा तेन सहस्रधारेण पावमान्यपुनन्दमा प्राजापत्यं पवित्रं चतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्य नीतिजमा पुनातु सोमस्वस्यावरणसमीक्षा यमो राजा पूर्णात् पुनातमा जातवेदा मोदयन्त्या पुनातु ओम नम सहस्रारहं पठ श्री सुदर्शन वाहन देवताभ्यो नमः गरुड्मन्ताय नमः आवाहयामि आवाह देवताभ्यो नमः अर्घ्यं समर्पयामि आद्यं समर्पयामि आचमनीयं समर्पयामि ओम आपोहिष्ठामयो भवस्तानमोर्जसातन महेरणाय चिक्षसे योमशिवतमोरसस्य वाजे देवनः उषधीव मातरः तस्माकरङ्गनामो यस्य क्षया यजिन्वद आपो जलयथाचनः ओम युवासवासः पर्वीद आगास्सौस्तेयान् भवति जायमानः पण्डीरासः कवय उन्नयन्ति स्वादियो मनसा देवयन्ताः ओम विष्णुराटमस विष्णु पुष्टमस विष्णु सप्रेष्ठो विष्णु स्योरस विष्णु द्रोमस वैष्णवमसि विष्णवे त्वा गन्धध्वारान्दुरादर्शानित्यपुष्टाङ्करीषणीं ईश्वरीं सर्वभूतानां तान्तावह्वये श्रियम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमणवगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषारहम् अश्वपूर्वामृतमध्याम् अस्यादप्रबोधिनीं श्रियं देवीं वह्मये श्रीमान् देवी जुषुरा कांसोऽस्मितां हिरण्यप्राकारामात्मां ज्वलन्तीं कृपां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो बह्वये श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्यतां तां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तमवृक्षोदबिल्वः
तस्य फलानि तपसानुसन्तमायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसखकीर्तिश्च मया सह राजर्भोतोऽस्मि राज्येऽस्मिन् कीर्तिमर्जन् ददातु मे क्षिप्शिपासाम्बरान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभोजमसमत्रिं च सर्वान् निर्मृत मे गृहात् नित्यमुष्टाङ्गरीशिनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं स्वैर्मे वदतु अलक्ष्मीर्मे नश्यतु मनश्काममाकोटिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीधरां यशः कर्दमेन प्रजा भूता मयि सम्भवगर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आवस्फुरन्तु सिघ्नानि चिक्केतवस मे गृहे ईशदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यक्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रबोधङ्गाबोधाश्वश्वाः विन्ध्येयं पुरुषानहम् पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायदाक्षि विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं महिषन्नदत्वा ॐ महादेव्यै च विद्महे विष्णुभक्त्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभोमिं विश्वदा धृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वम् यद्भूतं यच्च भव्यं वृथामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अधोऽध्यायाकृष्टपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽब्धमुदयः पुरुषः पादोऽस्येहा भवात् पुनः तथा विश्वं व्यक्रामत् शासनाञ्चलेऽभि तस्मात् विराजजायत विराजो अधिपुरुषः स यादोऽत्यरिष्यत पश्चाद्भो विरुदो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत असन्तो अस्यासीदाज्यम् ग्रीष्म युग्म शरद्धविः सप्तास्यासन् परिदयः त्रिसप्तसमितः कृताः देवा यज्ञं तन्वानाः अबद्धं पुरुषं भजं यज्ञं वरेष प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयुजन्त साध्यार्थे तस्माज्ञा सर्वभूतः तस्मादिग्रे सन्धागं जग्रे तस्मादजायत तस्मादस्माजायन्त एके चोपजातः गावो हजग्रे तस्माज्जाता अजावयः यत्पुरुषं विदधो कतिराज्यकल्पयन् मुखङ्किमस्य कौ बाहु का भूरुपादामुच्छ्रेते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः गुरुदस्य यद्वैश्यः पद्यागं शूद्रो अजायत चन्द्रमामनशो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं श्रीष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्तोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं नमदस्सुवारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यतास्ते धारा पुरस्ताद्यमुदा जहार शक्रप्रविद्वां प्रयसहस्रः तमेवं विद्वान् मृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमैदन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते अनागं महिमानः सन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ अभ्यस्तम्भोजपृथिव्येनदाश्च विश्वकर्मणस्वावर्तदादि तस्य प्रश्नाभिधरद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेनं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमुदय भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमाना बहुधा विजायते तस्य रीराः प्रजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये
स्वचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यद्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वते प्रीतये लक्ष्मीस्तवत्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ जातम् इष्टं महिषाणाम् अहं महिषाणां सर्वं महिषाणां ॐ तच्छय्योरागुणिमहे गादं यज्ञाय गादं यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगादवेशजं षण्णास्तद्विपदेः सिञ्चतुष्पदे ॐ शान्तिः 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 ॐ वस्त्रार्थम् अक्षतान् समर्पयामि हरिद्रादि चूर्णं समर्पयामि कुङ्कुमादि परिमळ द्रव्याणि समर्पयामि पुष्पं समर्पयामि ओम मूर्धनानंदिव ओम आयनेते परायणे दूर्वाजहन्त पुष्पिणी దండన ముట్టుకోండి ఓం ఆయనేతే పరాయणे दूर्वाजहन्त पुष्पिणी तदाश्च पुण्डरीकानि समुद्रस्य गृहायिमे पुष्पं समर्पयामि धूपमाग्रापयामि ओम मूर्धनानंदिवो अर्धं पृथिव्या वै श्वानरमृताय जातमग्निं कविगम्भीराजमलिन्दनानामासन्नापात्रं जनयन्तदेवाः सुपरिमलधूपमाग्रापयामि प्रत्यक्षदीपं दर्शयामि धूपदीपान्तरं शुद्धा आचमनीयं समर्पयामि सद्यस्काल फलं निवेदयामि ముందు కొట్టేసి నీళ్ళని కారు మీద అసలు పోయకండి జస్ట్ కింద వదిలేసుకోండి ముందు పెట్టేసుకోండి చాలు ప్రోక్ష్య పరిశిష్య సత్యం వర్తేన పరిశించామస్తు ఓం దేవసత్వ సవిత ప్రసవే బాహుభ్యాం పుష్పహస్తాభ్యాం మధ్య మధ్య పాణి ముద్దానఘోషమస్తు ప్రక్షాళనం పాదప్రక్షాళనం ఆచమనీయతాం భూతదక్షి నమస్కార సర్వోపచారభూజాన్ సమర్పయామి ఇటు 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 నిమ్మకాయలు ఉన్నాయి తర్వాత ఇది కాయల కింద పెట్టడానికి కదా కాయల కింద పెట్టేసి ఒకసారి ప్రదక్షిణ చేస్తుంది ఓం మానోహ్యంసే జాతవేదో గామస్వంపరజంజగద అవిభ్రదజ్ఞాయ శ్రీయామ పరిపాదయా ఓం మానోహ్యంసే జాతవేదో గామస్వంపరజంజగద అవిభ్రదజ్ఞాయ శ్రీయామ పరిపాదయా ఓం మానోహ్యంసే జాతవేదో గామస్వంపరజంజగద అవిభ్రదజ్ఞాయ శ్రీయామ పరిపాదయా లెఫ్ట్ లెగ్ తోటి కాకుండా లెఫ్ట్ లెగ్ తోటి కాకుండా రైట్ లెగ్ తోటి ఒక అడుగు రైట్ లెగ్ తోటి అంతే కొద్దిగా ముందుకు వచ్చేసి మీ ఎక్కడనే ఉండండి చదువుకోండి మంచిగా కాయేన వాచా మనసేంద్రియైర్వా సకలం పరస్మై నారాయణాయేతి సమర్పయామి. సుఖమైన ప్రయాణము కలిగించాలనేసి ఆ గరుత్మంతుడిని కోరుకొని నరసింహస్వామిని హయగ్రీవస్వామిని ఇష్టదేవత కులదేవత అని మనసులో ధ్యానం చేసుకోండి. ఆకాశయానాన్ని సులువుగా చేసిన ఎదురుగా ఉన్న ఆంజనేయ స్వామికి నమస్కారం చేసుకుని మీ ముగ్గురు కాలికి చక్కగా పెళ్ళి రండి.
కూలింగ్